श्रीलक्ष्मी नृसिंह हृदय स्तोत्र विनियोगः। ओम अस्य श्रीलक्ष्मी नृसिंह हृदय महामन्त्रस्य प्रहलाद ऋषिः श्रीलक्ष्मी नृसिंहो देवता अनुष्टुप् छन्दः मम ईप्सितार्थ सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। ओम सत्यं ज्ञानेन्द्रिय सुखं क्षीराम्भुनिधिमध्यगं योगारूढं प्रसन्नास्यं नानाभरणभूषितं महाचक्रं महाविष्णुं त्रिनेत्रं च पिनाकिनं श्वेताहिवासं श्वेतांगं सूर्यचन्द्रादिपार्श्वगं। श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्दोनुच्यतो जीवः सिंहशब्देन च स्वरः तयोरेक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति। नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च। नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये। नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतं नृसिंहभक्ता ये लोके ते ज्ञानिनमितीरिताः विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते। माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शनसमाक्षरः वासुदेवो मयातीतो नारायणसमप्रभः निर्मलो निरहंकारो निर्माल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन मूढा वदन्त्येव मवतारमनीश्वरं नृसिंहं परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभः नारसिंहः परं दैवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारेव प्रबोधितः ओंकारो मंत्रराजश्च लोके मोक्षप्रदायकः नृसिंह भक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते। सकारो जीववाची स्याद्धिकारः परमेश्वरः हकाराकारयोरेक्यं महावाक्यं ततो भवेत् ओंकार जाप्रेतमुक्तिः काश्यां मरणं तथा नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा तस्मात् सर्वप्रयत्नेन मंत्रराजमिति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरौ श्रीरामतापनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंहः प्रसीद मे नृसिंहो भगवान् माता श्रीनृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मंत्रतः षण्यवत्यश्च करणी यावती तृप्तिरिष्यते
पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरं सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम् अपार भवराराब्धौ सततं पततां नृणां नृसिंह मन्त्रराजोऽयं नाविको भाष्यते बुधैः यमपाशेन बद्धानां पङ्गुमुवैतिष्ठतां नृणां नृसिंह मन्त्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दष्ट्राणां विवेकगतचेतसां नृसिंह मन्त्रराजोऽयं गारुडो मन्त्र उच्यते अज्ञानतमसां नृणां मन्दभद्वान्तचक्षुषां नृसिंह मन्त्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छायासंश्रयमिच्छतां नृसिंह मन्त्रराजश्च भक्तमानसपञ्चरं नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरं वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य सन्दर्शनविशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गतावाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीय बुद्धिवनिता नटे नृत्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधु पीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दन्ति माधवं श्रीमन्नृसिंहपादाब्ज रेणुं विधि सुभक्षणं मदीय चित्तहंसोऽयं मनोवश्यं न याति मे श्रीनृसिंहं पितामह्यं माता च नरकेसरी वर्तते ता भुवौ नित्यं रोवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंहः शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्तनां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्दो नृच्यतो जीवः सिंहशब्देन च स्वरः तयोरेक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतं नृसिंहभक्ता ये लोके ते ज्ञानिनमितीरिताः विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शन समाक्षरः वासुदेवो मयातीतो नारायण समप्रभ निर्मलो निरहंकारो निर्माल्यो यो निरंजनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचर नियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन् मूढा वदन्त्येव मवतारमनीश्वरं
नृसिंहं परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभः नारसिंहः परं दैवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति ओंकारेभ्यश्च पूतात्मा ओंकारेव प्रबोधितः ओंकारो मंत्रराजश्च लोके मोक्षप्रदायकः नृसिंह भक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते सकारो जीववाची स्याद्धिकारः परमेश्वरः हकाराकारयोरेक्यं महावाक्यं ततो भवेत् ओंकार जाप्रेतमुक्तिः काश्यां मरणं तथा नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा तस्मात् सर्वप्रयत्नेन मंत्रराजमिति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरौ श्रीरामतापनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंहः प्रसीद मे नृसिंहो भगवान् माता श्रीनृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः षण्यवत्यश्च करणीं यावती तृप्तिरिष्यते पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरं सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम् अपार भवराराब्धौ सततं पततां नृणां नृसिंह मंत्रराजोऽयं नाविको भाष्यते बुधेः यमपाशेन बद्धानां पंगुं वै तिष्ठतां नृणां नृसिंह मंत्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दष्ट्राणां विवेकगतचेतसां नृसिंह मंत्रराजोऽयं गारुडो मंत्र उच्यते अज्ञानतमसां नृणां मंदभद्वान्तचक्षुषां नृसिंह मंत्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छाया संश्रयमिच्छतां नृसिंह मंत्रराजश्च भक्तमानसपञ्चरं नृसिंहो भास्करो भूत्वा प्रकाशयति मंदिरं वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य संदर्शन विशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गतावाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन्नृसिंह पादाब्जं नत्वा रङ्गप्रवेशिता मदीय बुद्धि वनिता नटे नृत्यति सुंदरी श्रीमन्नृसिंह पादाब्ज मधुपीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढ़ा निंदन्ति माधवं श्रीमन्नृसिंह पादाब्ज रेणुं विधि सुभक्षणं मदीय चित्तहंसोऽयं मनोवश्यं न याति मे श्रीनृसिंहं पितामह्यं माता च नरकेसरी वर्तते ता भुवौ नित्यं रौवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंहः शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंह पादाब्ज द्वन्द्वं मे हृदये सदा वर्तनां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंहः सम्प्रसीदति
त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत्। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम्। इह लोके शुभान् कामान् परत्र च पराङ्गितम्। श्री नृसिंहः परं ब्रह्म, श्री नृसिंहः परशिवः, नृसिंहः परमो विष्णुः, नृसिंहः सर्वदेवता। नृशब्देनोच्यतो जीवः, सिंहशब्देन च स्वरः। तयोरेक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति। नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः। नृसिंहेनैव जीवन्ति, नृसिंहे प्रविशन्ति च। नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये। नृसिंहात् परमं नास्ति, नृसिंहं कुलदैवतं। नृसिंहभक्ता ये लोके ते ज्ञानी नमितीरिताः। विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः। न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते। माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः। नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः। नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः। मायया वेदितात्मा च सुदर्शनसमाक्षरः। वासुदेवो मयातीतो नारायणसमप्रभः। निर्मलो निरहङ्कारो निर्माल्यो यो निरञ्जनः। सर्वेषां चापि भूतानां हृदयाम्भोजवासकः। अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः। चराचरस्वरूपी च चराचरनियामकः। सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः। नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः। केचिन मूढा वदन्त्येव मवतारमनीश्वरम्। नृसिंहं परमात्मानं सर्वभूतनिवासिनं। तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत्। सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभः। नारसिंहः परं दैवं नारसिंहो जगद्गुरुः। नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारेव प्रबोधितः। ओंकारो मंत्रराजश्च लोके मोक्षप्रदायकः। नृसिंह भक्ता ये लोके निर्भया निर्विकारकाः। तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते। सकारो जीववाची स्याद्धिकारः परमेश्वरः। हकाराकारयोरेक्यं महावाक्यं ततो भवेत्। ओंकारजा प्रेतमुक्तिः काश्यां मरणं तथा। नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मन्त्रराजमिति ध्रुवं। सर्वेषां चापि वेदानां देवतानां तथैव च। सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरौ। श्रीरामतापनीयस्य गोपालस्यापि तापिनः। नृसिंहतापनीयस्य कलां नार्हति षोडशीं। श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंहः प्रसीद मे। नृसिंहो भगवान् माता श्रीनृसिंहः पिता मम। नृसिंहो मम पुत्रश्च नरकात्रायते यतः। सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः। अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च। यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः। षण्यवत्यश्च करणीं यावती तृप्तिरिष्यते। पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते। अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरं। सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै। नृसिंह स्मरणाल्लोके तारकं भवतारकम्। अपार भवराराब्धौ सततं पततां नृणां।
नृसिंह मंत्रराजोऽयं नाविको भाष्यते बुधेः यमपाशेन बद्धानां पंगुं वै तिष्ठतां नृणां नृसिंह मंत्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दष्ट्राणां विवेकगतचेतसां नृसिंह मंत्रराजोऽयं गारुडो मंत्र उच्यते अज्ञानतमसां नृणां मंदभद्वान्तचक्षुषां नृसिंह मंत्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छाया संश्रयमिच्छतां नृसिंह मंत्रराजश्च भक्तमानसपञ्चरं नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरं वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य सन्दर्शनविशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गता वाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन्नृसिंह पादाब्जं नत्वा रङ्गप्रवेशिता मदीय बुद्धि वनिता नटे नृत्यति सुंदरी श्रीमन्नृसिंह पादाब्ज मधु पीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढ़ा निंदन्ति माधवं श्रीमन्नृसिंह पादाब्ज रेणुं विधि सुभक्षणं मदीय चित्तहंसोऽयं मनोवश्यं न याति मे श्रीनृसिंहं पितामह्यं माता च नरकेसरी वर्तते ता भुवौ नित्यं रौवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंहः शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंह पादाब्ज द्वन्द्वं मे हृदये सदा वर्तनां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्देनोच्यतो जीवः सिंहशब्देन च स्वरः तयोरेक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतं नृसिंहभक्ता ये लोके ते ज्ञानी नमितीरिताः विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शन समाक्षरः वासुदेवो मयातीतो नारायण समप्रभ निर्मलो निरहंकारो निर्माल्यो यो निरंजनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचर स्वरूपी च चराचर नियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन मूढा वदन्त्येव मवतारमनीश्वरं नृसिंहं परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभः नारसिंहः परं दैवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च
तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारेव प्रबोधितः। ओंकारो मंत्रराजश्च लोके मोक्षप्रदायकः। नृसिंह भक्ता ये लोके निर्भया निर्विकारकाः। तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते। सकारो जीववाची स्याद्धिकारः परमेश्वरः। हकाराकारयोरेक्यं महावाक्यं ततो भवेत्। ओंकारजा प्रेतमुक्तिः काश्यां मरणं तथा। नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मंत्रराजमिति ध्रुवं। सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरौ। श्रीरामतापनीयस्य गोपालस्यापि तापिनः। नृसिंहतापनीयस्य कलां नार्हति षोडशीं। श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंह प्रसीद मे। नृसिंहो भगवान् माता श्रीनृसिंह पिता मम। नृसिंहो मम पुत्रश्च नरकात्रायते यतः। सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः। अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च। यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः। षण्यवत्यश्च करणीं यावती तृप्तिरिष्यते। पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते। अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरं। सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै। नृसिंह स्मरणाल्लोके तारकं भवतारकम्। अपार भवराराब्धौ सततं पततां नृणां। नृसिंह मंत्रराजोऽयं नाविको भाष्यते बुधेः। यमपाशेन बद्धानां पंगुमुवै तिष्ठतां नृणां। नृसिंह मंत्रराजोऽयं ऋषयः परिकीर्तितः। भवसर्पेण दष्ट्राणां विवेकगतचेतसां। नृसिंह मंत्रराजोऽयं गारुडो मंत्र उच्यते। अज्ञानतमसां नृणां मंदभद्वान्तचक्षुषां। नृसिंह मंत्रराजोऽयं प्रयासं परिकीर्तितः। तापत्रयाग्निदग्धानां छाया संश्रयमिच्छतां। नृसिंह मंत्रराजश्च भक्तमानसपञ्चरं। नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरं। वेदान्तवनमध्यस्था हरिणी मृग इष्यते। नृसिंह नीलमेघस्य संदर्शन विशेषतः। मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम्। अन्यत्र निर्गतावाला मातरं परिलोकय। यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात्। श्रीमन्नृसिंह पादाब्जं नत्वा रङ्गप्रवेशिता। मदीय बुद्धि वनिता नटे नृत्यति सुंदरी। श्रीमन्नृसिंह पादाब्ज मधु पीत्वा मदोन्मदः। मदीया बुद्धिमालोक्य मूढ़ा निन्दन्ति माधवम्। श्रीमन्नृसिंह पादाब्ज रेणुं विधि सुभक्षणम्। मदीय चित्तहंसोऽयं मनोवश्यं न याति मे। श्रीनृसिंहं पितामह्यं माता च नरकेसरी। वर्तते ता भुवौ नित्यं रौवहं पर्यामि वै। सत्यं सत्यं पुनः सत्यं नृसिंहः शरणं मम। अहो भाग्यं नारसिंहो गतिर्मम। श्रीमन्नृसिंह पादाब्ज द्वन्द्वं मे हृदये सदा। वर्तनां नित्यं दृढभक्तिं प्रयच्छ मे। नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति। नृसिंह हृदयं यस्तो पठे नित्यं समाहितः। नृसिंहत्वं समाप्नोति नृसिंहः सम्प्रसीदति। त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः। राजद्वारे सभास्थाने सर्वत्र विजयी भवेत्। यं यं चिन्तयते कामं
तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम्। श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्देनोच्यतो जीवः सिंहशब्देन च स्वरः तयोरेक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति। नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च। नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये। नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतं नृसिंहभक्ता ये लोके ते ज्ञानिनमितीरिताः विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते। माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शनसमाक्षरः वासुदेवो मयातीतो नारायणसमप्रभः निर्मलो निरहङ्कारो निरमाल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन मूढा वदन्त्येव मवतारमनीश्वरम् नृसिंहं परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभः नारसिंहः परं दैवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारेव प्रबोधितः ओंकारो मंत्रराजश्च लोके मोक्षप्रदायकः नृसिंह भक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते। सकारो जीववाची स्याद्धिकारः परमेश्वरः हकाराकारयोरेक्यं महावाक्यं ततो भवेत् ओंकार जाप्रेत मुक्तिः काश्यां मरणं तथा नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा तस्मात् सर्वप्रयत्नेन मंत्रराजमिति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरौ श्रीरामतापनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंहः प्रसीद मे नृसिंहो भगवान् माता श्रीनृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः षण्यवत्यश्च करणी यावती तृप्तिरिष्यते पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरं सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम् अपार भवराराब्धौ सततं पततां नृणाम्
नृसिंहमन्त्रराजोऽयं नाविको भाष्यते बुधैः यमपाशेन बद्धानां पङ्गुं वै तिष्ठतां नृणां नृसिंहमन्त्रराजोऽयं ऋषयः परिकीर्तितः भवसर्पेण दष्ट्राणां विवेकगतचेतसां नृसिंहमन्त्रराजोऽयं दारुडो मन्त्र उच्यते अज्ञानतमसां नृणां मन्दभद्वान्तचक्षुषां नृसिंहमन्त्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छायासंश्रयमिच्छतां नृसिंहमन्त्रराजश्च भक्तमानसपञ्चरं नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरं वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य सन्दर्शनविशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गतावाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीयबुद्धिवनिता नटी नृत्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधुपीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दन्ति माधवं श्रीमन्नृसिंहपादाब्ज रेणुं विधि सुभक्षणं मदीयचित्तहंसोऽयं मनोवश्यं न याति मे श्रीनृसिंहं पितामह्यं माता च नरकेसरी वर्तते ता भुवौ नित्यं रौवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंहः शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्तनां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम् श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्दो नृच्यतो जीवः सिंहशब्देन च स्वरः तयोरेक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतं नृसिंहभक्ता ये लोके ते ज्ञानिनमितीरिताः विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शनसमाक्षरः वासुदेवो मयातीतो नारायणसमप्रभ निर्मलो निरहङ्कारो निर्माल्यो यो निरञ्जनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन मूढा वदन्त्येव मवतारमनीश्वर नृसिंहं परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् भवेत् सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभः नारसिंहः परं दैवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च
तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति। ओंकारेभ्यश्च पूतात्मा ओंकारेव प्रबोधितः। ओंकारो मंत्रराजश्च लोके मोक्षप्रदायकः। नृसिंह भक्ता ये लोके निर्भया निर्विकारकाः। तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते। सकारो जीववाची स्याद्धिकारः परमेश्वरः। हकाराकारयोरेक्यं महावाक्यं ततो भवेत्। ओंकारजा प्रेतमुक्तिः काश्यां मरणं तथा। नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा। तस्मात् सर्वप्रयत्नेन मंत्रराजमिति ध्रुवं। सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरौ। श्रीरामतापनीयस्य गोपालस्यापि तापिनः। नृसिंहतापनीयस्य कलां नार्हति षोडशीं। श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः। श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंह प्रसीद मे। नृसिंहो भगवान् माता श्रीनृसिंह पिता मम। नृसिंहो मम पुत्रश्च नरकात्रायते यतः। सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः। अश्वमेध सहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च। यावत् फलं समाप्नोति तावदाप्नोति मंत्रतः। षण्यवत्यश्च करणीं यावती तृप्तिरिष्यते। पितॄणां तावती प्रीतिः मंत्रराजस्य जायते। अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं। तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरं। सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै। नृसिंह स्मरणाल्लोके तारकं भवतारकम्। अपार भवराराब्धौ सततं पततां नृणाम्। नृसिंह मंत्रराजोऽयं नाविको भाष्यते बुधैः। यमपाशेन बद्धानां पंगुमुवै तिष्ठतां नृणाम्। नृसिंह मंत्रराजोऽयं ऋषयः परिकीर्तितः। भवसर्पेण दष्ट्राणां विवेकगतचेतसां। नृसिंह मंत्रराजोऽयं गारुडो मंत्र उच्यते। अज्ञानतमसां नृणां मंदभद्वान्तचक्षुषां। नृसिंह मंत्रराजोऽयं प्रयासं परिकीर्तितः। तापत्रयाग्निदग्धानां छाया संश्रयमिच्छतां। नृसिंह मंत्रराजश्च भक्तमानसपञ्चरम्। नृसिंहो भास्करो भूत्वा प्रकाशयति मंदिरम्। वेदान्तवनमध्यस्था हरिणी मृग इष्यते। नृसिंह नीलमेघस्य संदर्शन विशेषतः। मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम्। अन्यत्र निर्गता वाला मातरं परिलोकय। यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात्। श्रीमन्नृसिंह पादाब्जं नत्वा रंगप्रवेशिता। मदीय बुद्धि वनिता नटे नृत्यति सुंदरी। श्रीमन्नृसिंह पादाब्ज मधु पीत्वा मदोन्मदः। मदीया बुद्धिमालोक्य मूढ़ा निंदन्ति माधवम्। श्रीमन्नृसिंह पादाब्ज रेणुं विधि सुभक्षणम्। मदीय चित्तहंसोऽयं मनोवश्यं न याति मे। श्रीनृसिंहं पितामह्यं माता च नरकेसरी। वर्तते ता भुवौ नित्यं रौवहं पर्यामि वै। सत्यं सत्यं पुनः सत्यं नृसिंहः शरणं मम। अहो भाग्यं नारसिंहो गतिर्मम। श्रीमन्नृसिंह पादाब्ज द्वन्द्वं मे हृदये सदा। वर्तनां नित्यं दृढभक्तिं प्रयच्छ मे। नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति। नृसिंह हृदयं यस्तो पठे नित्यं समाहितः। नृसिंहत्वं समाप्नोति नृसिंहः सम्प्रसीदति। त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः। राजद्वारे सभास्थाने सर्वत्र विजयी भवेत्। यम यम चिन्तयते कामं तं तं प्राप्नोति निश्चितम्। इह लोके शुभान् कामान्
परत्र च पराङ्गितम् श्रीनृसिंहः परं ब्रह्म श्रीनृसिंहः परशिवः नृसिंहः परमो विष्णुः नृसिंहः सर्वदेवता नृशब्दो नृच्यतो जीवः सिंहशब्देन च स्वरः तयोरेक्यं श्रुतिप्रोक्तं यः पश्यति स पश्यति नृसिंहदेव जायन्ते लोकः स्थावरजङ्गमाः नृसिंहेनैव जीवन्ति नृसिंहे प्रविशन्ति च नृसिंहो विश्वमुत्पाद्य प्रविश्य तदनन्तरं राजभिक्षुस्वरूपेण नृसिंहस्य स्मरन्ति ये नृसिंहात् परमं नास्ति नृसिंहं कुलदैवतं नृसिंहभक्ता ये लोके ते ज्ञानिनमितीरिताः विरक्ता दयया युक्ताः सर्वभूतसमीक्षणाः न्यस्तसंसारयोगेन नृसिंहं प्राप्नुवन्ति ते माहात्म्यं यस्य सर्वे अपि वदन्ति निगमागमाः नृसिंहः सर्वजगतां कर्ता भोक्ता न चापरः नृसिंहो जगतां हेतुः बहिर्याया अवलम्बनः मायया वेदितात्मा च सुदर्शन समाक्षरः वासुदेवो मयातीतो नारायण समप्रभ निर्मलो निरहंकारो निर्माल्यो यो निरंजनः सर्वेषां चापि भूतानां हृदयाम्भोजवासकः अतिश्रेष्ठः सदानन्दो निर्विकारो महामतिः चराचरस्वरूपी च चराचरनियामकः सर्वेश्वरः सर्वकर्ता सर्वात्मा सर्वगोचरः नृसिंह एव यः साक्षात् प्रत्यगात्मा न संशयः केचिन मूढा वदन्त्येव मवतारमनीश्वरं नृसिंहं परमात्मानं सर्वभूतनिवासिनं तस्य दर्शनमात्रेण सूर्यस्यालोकवद् सर्वं नृसिंह एवेति संग्रहात्मा सुदुर्लभः नारसिंहः परं दैवं नारसिंहो जगद्गुरुः नृसिंहेति नृसिंहेति प्रभाते ये पठन्ति च तेषां प्रसन्नो भगवान् मोक्षं सम्यक् प्रयच्छति ओंकारेभ्यश्च पूतात्मा ओंकारेव प्रबोधितः ओंकारो मंत्रराजश्च लोके मोक्षप्रदायकः नृसिंह भक्ता ये लोके निर्भया निर्विकारकाः तेषां दर्शनमात्रेण सर्वपापः प्रमुच्यते सकारो जीववाची स्याद्धिकारः परमेश्वरः हकाराकारयोरेक्यं महावाक्यं ततो भवेत् ओंकार जाप्रेत मुक्तिः काश्यां मरणं तथा नृसिंह स्मरणादेव मुक्तिर्भवति नान्यथा तस्मात् सर्वप्रयत्नेन मंत्रराजमिति ध्रुवं सर्वेषां चापि वेदानां देवतानां तथैव च सर्वेषां चापि शास्त्राणां तात्पर्यं नृहरौ हरौ श्रीरामतापनीयस्य गोपालस्यापि तापिनः नृसिंहतापनीयस्य कलां नार्हति षोडशीं श्रीमन्मन्त्रमहाराज नृसिंहस्य प्रसादतः श्रीनृसिंहो नमस्तुभ्यं श्रीनृसिंहः प्रसीद मे नृसिंहो भगवान् माता श्रीनृसिंहः पिता मम नृसिंहो मम पुत्रश्च नरकात्रायते यतः सर्वदेवात्मको यश्च नृसिंहः परिकीर्तितः अश्वमेधसहस्राणि वाजपेयशतानि च काशीरामेश्वरादीनि फलान्यपि निशम्य च यावत् फलं समाप्नोति तावदाप्नोति मन्त्रतः षण्यवत्यश्च करणी यावती तृप्तिरिष्यते पितॄणां तावती प्रीतिः मन्त्रराजस्य जायते अपुत्रस्य गतिर्नास्ति इति स्मृत्या यदीरितं तत्तु लक्ष्मी नृसिंहस्य भक्तिमात्रावगोचरं सर्वाणि तर्कमीमांसा शास्त्राणि परिहाय वै नृसिंह स्मरणाल्लोके तारकं भवतारकम् अपार भवराराब्धौ सततं पततां नृणां नृसिंह मंत्रराजोऽयं नाविको भाष्यते बुधैः यमपाशेन बद्धानां पंगुं वै तिष्ठतां नृणां नृसिंह मंत्रराजोऽयं ऋषयः परिकीर्तितः
भवसर्पेण दष्ट्राणां विवेकगतचेतसां नृसिंहमन्त्रराजोऽयं गारुडो मन्त्र उच्यते अज्ञानतमसां नृणां मन्दभद्वान्तचक्षुषां नृसिंहमन्त्रराजोऽयं प्रयासं परिकीर्तितः तापत्रयाग्निदग्धानां छायासंश्रयमिच्छतां नृसिंहमन्त्रराजश्च भक्तमानसपञ्चरं नृसिंहो भास्करो भूत्वा प्रकाशयति मन्दिरं वेदान्तवनमध्यस्था हरिणी मृग इष्यते नृसिंह नीलमेघस्य सन्दर्शनविशेषतः मयूरा भक्तिमन्तश्च नृत्यन्ति प्रीतिपूर्वकम् अन्यत्र निर्गतावाला मातरं परिलोकय यथा यथा हि तुष्यन्ते नृसिंहस्यावलोकनात् श्रीमन्नृसिंहपादाब्जं नत्वा रङ्गप्रवेशिता मदीयबुद्धिवनिता नटे नृत्यति सुन्दरी श्रीमन्नृसिंहपादाब्ज मधुपीत्वा मदोन्मदः मदीया बुद्धिमालोक्य मूढा निन्दन्ति माधवं श्रीमन्नृसिंहपादाब्ज रेणुं विधि सुभक्षणं मदीयचित्तहंसोऽयं मनोवश्यं न याति मे श्रीनृसिंहं पितामह्यं माता च नरकेसरी वर्तते ता भुवौ नित्यं रौवहं पर्यामि वै सत्यं सत्यं पुनः सत्यं नृसिंहः शरणं मम अहो भाग्यं नारसिंहो गतिर्मम श्रीमन्नृसिंहपादाब्ज द्वन्द्वं मे हृदये सदा वर्तनां नित्यं दृढभक्तिं प्रयच्छ मे नृसिंह तुष्टो भक्तोऽयं भुक्तिं मुक्तिं प्रयच्छति नृसिंह हृदयं यस्तो पठे नित्यं समाहितः नृसिंहत्वं समाप्नोति नृसिंहः सम्प्रसीदति त्रिसन्ध्यं यः पठे नित्यं मन्दवारे विशेषतः राजद्वारे सभास्थाने सर्वत्र विजयी भवेत् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् इह लोके शुभान् कामान् परत्र च पराङ्गितम्।